अभिवादये अहमस्मि नारायणदत्त मिश्रः अत्र भवताम् अत्र भवतीनां च स्वागतं डीडी न्यूज वार्ता प्रसारणेस्मिन् अथ वार्ताः अद्य प्रधानमंत्री नरेन्द्र मोदी पुणे नगरं समेत्य विंशति नगराणां कृते स्मार्ट सिटी परियोजनानां शुभारंभं विधास्यति अनेन सहैव स्मार्ट सिटी समाह्वान प्रतिस्पर्धायाः प्रथमचरणे चितेषु एषु नगरेषु परियोजनानुगुणं क्रियान्वयनं प्रारप्स्यते प्रधानमन्त्रिणा तावत् पुणे नगरे आयोजयिष्यमाणे एकस्मिन् कार्यक्रमे स्मार्ट सिटी योजनान्तर्गतं 14 योजनाः समारप्स्यन्ते प्रधानमंत्री नरेन्द्र मोदी द्विदिवसीयां उज्बेकिस्तान यात्रां सफलतया सम्पाद्य स्वदेशं सम्प्राप्तः उज्बेकिस्ताने शंघाई सहयोग संघटनस्य उपवेशने भारतस्य पूर्ण सदस्यतायाः कृते प्रक्रियायै अन्त्यरूपं प्रदत्तम् अवसरेस्मिन् प्रधानमंत्री प्रत्यपादयत् यत् भारतं शंघाई सहयोग संघटनीय परिवारस्य अंगत्वेन भविष्यति ताश्कंदे शंघाई सहयोग संघटनस्य सदस्य देशानां प्रेक्षक देशानां च विस्तारितोपवेशनं संबोधयन् अब्रवीत् यत् शंघाई सहयोग संघटनीय देशैः साकं भारतस्य संबंधाः ऐतिहासिकाः परमाण्वापूर्ति कर्तृसमूहस्य उपवेशनं सम्पन्नम् उपवेशनेस्मिन् भारतस्य सदस्यता विषये कश्चिदपि निर्णयो नैव विहितः अमेरिकया प्रोक्तं यत् तत् परमाण्वापूर्ति कर्तृसमूह सदस्यतायै गभीरं विचारार्थं समीहते संप्रति द्रुतवार्ताः यूरोपीय संघं परित्यक्तुं ब्रिटेन वास्तव्यैः बहुमतेन निर्णयो विहितः सूच्यते यत् प्रधानमंत्री कैमरनः अक्टूबर मासस्य अनन्तरं स्वीयपदं त्यक्ष्यति वित्तमंत्री अरुण जेटली अब्रवीत् यत् भारतं यूरोपीय संघं परित्यक्तुं ब्रिटेन देशस्य जनमत संग्रहं सम्मानयति सममेव वित्तमंत्रिणा उदीरितं यत् जनमत संग्रहस्य परिणामं सम्मुखीकर्तुं भारतं सर्वदा सज्जितं वर्तते वित्तमंत्री अरुण जेटली पंचदिवसीय चीन यात्रा निरतो वर्तते गतदिने बीजिंग नगरे इन्वेस्ट इन इंडिया इति कार्यक्रमस्य प्रथमं उपवेशनं संबोधयन् वित्तमंत्री अब्रवीत् यत् एकतः अन्येषु देशेषु आर्थिक मान्द्यम् अवर्तत अपरतः वैश्विक पटले भारतेन आर्थिक वृद्धि मितीय स्तरे परिष्कारात्मिका छविः उपस्थापिता गृहमंत्री राजनाथ सिंहो गतदिने सप्तभिः नक्सल दुष्प्रभावित राज्यैः सह एकं महत्वपूर्णं समीक्षोपवेशनं कृतवान् उपवेशनेऽस्मिन् छत्तीसगढ़ आंध्रप्रदेश महाराष्ट्र बिहार तेलंगाना राज्यानि समेत्य सप्त नक्सल पीड़ित राज्यानां विकास कार्यानां समीक्षा विहिता राष्ट्रपतिना प्रणब मुखर्जिना इन रेजिडेंस इति कार्यक्रमस्य अंतर्गतम् अस्य मासस्य 28 दिनांकतः 24 दिनांक पर्यन्तम् आईआईटी इंडियन इंस्टीट्यूट ऑफ साइंस बेंगलुरु इंडियन इंस्टीट्यूट ऑफ साइंस एजुकेशन एंड रिसर्च इति संस्थानानां 28 छात्रेभ्यः राष्ट्रपति भवने स्थातुम् अवसरः प्रदत्तः कार्यक्रमेऽस्मिन् प्रथमवारं एतेषां संस्थानानां छात्राः सम्मिलिताः सन्ति जम्मू कश्मीरे सुरक्षाबलैः सह संजाते प्रतिसंघर्षे आहत्य 7 आतंकवादिनः व्यापादिताः गुप्तचर सूचनामवाप्य सेनानां आरक्षिबलानां च संयुक्तवृन्देन अन्वेषणाभियानम् इदं प्रवर्तितम् अमेरिकादेशे आयुध नियन्त्रण विधेः समर्थकेभ्यः आघातः सीनेट इति उच्चसदने शस्त्र नियन्त्रण प्रस्तावाय आवश्यकं मतं नैव अवाप्तम् चीनस्य पूर्वीये जिंगसु राज्ये भीषण जलाप्लावेन 78 जनाः मृताः अपरे भूयोऽपि 500 जनाः आहताः संवृत्ताः नूतनोपभोक्तृ संरक्षण विधेय अन्तर्गतं कस्यचिदपि वस्तुनः भ्रामक विज्ञापनाय प्रसिद्ध व्यक्तित्वाधायको विज्ञापनकर्ता अपि उत्तरदायी भविष्यति विधिरयं संसदः प्राइवेट सत्रे प्रस्तोष्यते भारतीय मुष्टामुष्टि क्रीडकाभ्यां विकासकृष्णेन मनोज कुमारेण च विश्व ओलंपिक अर्हता मुष्टामुष्टि क्रीडास्पर्धा मालिकायां कांस्य पदकम् अधिगतम् डीडी न्यूज दर्शकाः सविनयं विज्ञाप्यन्ते यत् साप्ताहिक्याः वार्तावल्याः वर्षैकपूर्त्यवसरे अद्य एकहोरात्मकः कार्यक्रमः प्रसारयिष्यते एतदर्थं च वार्तावलीप्रियाः दर्शकाः अद्य सायं 7 8 प्रसारयिष्यमाणं कार्यक्रमं शक्नुवन्ति द्रष्टुम् नाभावो विद्यते सदा असत् से सत् नहीं बन सकता है भव्य वार्तावली प्रातः काले मूषकाः तस्य समीपम् आगत्य अवदन् सर्वे स्वकीयं परिचयं यच्छन्तु अहं जीत्रां भट्टः भवान् कः
अहम जितेंद्र सिंह। सम्यक सम्यक, बहु समीचीनम्। एतत् वार्ता संस्करणं सम्पद्यते अधुना। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् शुभं मङ्गलम्।